श्री आञ्जनेयाष्टोत्तरशतनामावलिः ॐ आञ्जनीयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः देविमुत्राप्रदायकाय नमः ॐ अशोकवनिकाच्छेत्रे नमः ॐ सर्वमायाविभञ्जनाय नमः ॐ सर्वभन्धविमोक्त्रे नमः ॐ रक्षो विध्वंसकारकाय नमः परविद्यापरिहराय नमः ॐ परशौर्यविनाशनाय नमः ॐ परमन्त्रनिराकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः भीमसेनसहायकृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातद्रुमूलस्ताय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ॐ कपिसेनानायकाय नमः ॐ भविष्यचतुराननाय नमः कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ सञ्चलद्वालसन्नद्धललम्बमानशिखोज्वलाय नमः ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः बलपराक्रमाय नमः ॐ कारागृहविमोक्त्रे नमः ॐ श्रृङ्खलाभन्धमोचकाय नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः प्रतापवते नमः ॐ वानराय नमः ॐ केसरीसुताय नमः ॐ सीताशोकनिवारकाय नमः ॐ अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसदृशाननाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ वज्रकायाय नमः ॐ महद्युतये नमः ॐ चिरञ्जीविने नमः मभक्ताय नमः ॐ दैत्यकार्यभिघातकाय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः लङ्किणीभञ्जनाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ॐ गन्धमादनशैलस्ताय नमः ॐ लङ्कापुरविदाहकाय नमः सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुरार्चिताय नमः ॐ महातीजसे नमः ॐ रामचूडामणिप्रदाय नमः कामरूपिणे नमः ॐ पिङ्गळाक्षाय नमः ॐ वार्तिमैनाकपूजिताय नमः ॐ कबलीकृतमाताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महिरावणमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागधीशाय नमः ॐ नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवे नमः महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवनगाहर्त्रे नमः ॐ सुचये नमः ॐ वाग्मिने नमः ॐ दृढव्रताय नमः ॐ कालनेमिप्रमतनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ दाम्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्ठमदापहृते नमः ॐ योगिने नमः मकतालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः ॐ वज्रदंष्ट्राय नमः ॐ वज्रनखाय नमः ॐ रुद्रवीर्यासमुद्भवाय नमः ॐ इन्द्रजित्प्रहितामोघ ब्रह्मस्त्रविनिवारकाय नमः ॐ पादध्वजाग्रसंवासिने नमः ॐ शरपञ्जरभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्प्रीतिवर्धनाय नमः ॐ समेत श्रीरामपादसेवा दुरन्धराय नमः इति श्रीमदाञ्जने अष्टोत्तर शीतनामावळिः सम्पूर्णं ना वीडियो का न लैक्ति षेर् चिन् सब्स्क्रैब्ीयु